सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। दशकम् 86। साल्वो भैष्मे विवाहे यदुबलविजितश्चन्द्रचूडाद्विमानं विन्दन् सौभं समाये त्वयि वसति कुरून् त्वत्पुरीमभ्यभाङ्क्षीत्। प्रद्युम्नस्तं निरुन्धन् निखिल यदुभटैः न्यग्रहेदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तः। तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं निरुन्धाः स च किल गदया शार्गमभ्रंशयते। माया तातं विहिंसीत् अपि तव पुरतः तत्त्वयापि क्षणार्धं नाज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेदीत्। क्षिप्त्वा सौभं गदाचूर्णितमुदकनिधौ मङ्क्षुसाल्वेऽपि चक्रेणोत्कृत्ते दन्तवक्त्रः प्रसममभिपतन् अभ्यमुञ्चद्गदां ते। कौमोदक्याहतोऽसौ अपि सुकृतनिधिः चैद्यवत् प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः। त्वय्यायाते तजाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृताः चेलमालामनन्ताम्। अल्लान्तप्राप्त शर्वांशज मुनिचकित द्रौपदी चिन्तितोत प्राप्तशाकानमश्नन् मुनिगणमकृताः तृप्तिमन्तं वनान्ते। युद्धोद्योगेतमन्त्रे मिलति सतिवृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्थम्। भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतो भूः। जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा। को वद्यः कोऽत्र हन्ता तदिह वदभियं प्रोज्य मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपम्। भक्तो तं सेथ भीष्मे तव धरणिभरक्षेपकृत्यैकसत्ये नित्यं नित्यं विभिन्दन्ति अवनिभृतयुतं प्राप्तसादे च पार्थे। निःशस्त्रत्वत्प्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमतो वीक्ष्य मोदादपाघाः। युद्धे द्रोणस्य हस्तिस्थिररणभगदत्तेरिदं वैष्णवास्त्रं वक्षस्यादत्तचक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजं। नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत्। युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थाय सूत क्षयकृदतसुतं तत्पदे कल्पयित्वा यज्ञग्नं बल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते। संसुप्तद्रौपदेयक्षपणहतधियं द्रौणिमेत्यत्वदुःख्या तन्मुक्तं भ्राममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे। उच्चित्यै पाण्डवानां पुनरपि च विशत् उत्तरा गर्भमस्त्रे रक्षन् अङ्गुष्ठमात्रः किल जठरमगाः। चक्रपाणिर्विभो त्वं धर्मौघं धर्मसूनोः अभिदददखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययो निष्कल ब्रह्मभूयं संयाज्याताश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वां पवनपुरपते पाहि मां सर्वरोगात्। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।